अथ मङ्गलकवचम् अस्य श्री अङ्गारककवचस्तोत्रमन्त्रस्य कश्यपऋषिः अनुष्टुप् छन्दः अङ्गारको देवता भौमप्रीत्यर्थं जपे विनियोगः रक्तम्बरौ रक्तवपुः किरीटे चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूलो सदा मम स्याद्वरदः प्रशान्त अङ्गारकः शिरो रक्षेन् मुखं वेदरणे सुतः शवो रक्तम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाले च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहित कटिं मे ग्रहराजश्च मुखं चैव दरासुत जानुझङ्गे कुजः पातु पादौ भक्तप्रिय सदा सर्वन्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहन य इदं कवचं देव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशय इति श्रीमार्कण्डेयपुराणे मङ्गलकवचं सम्पूर्णम्।